श्री शनिवज्र पंजर कवचम्। ओम अस्य श्री शनैश्चर वज्र पंजर कवचस्य कश्यप ऋषिः अनुष्टुभ छन्दः। श्री शनैश्चर देवता श्री शनैश्चर प्रीत्यर्थे जपे विनियोगः। नीलांबरो नीलवपुः किरीटी गृध्रस्थितस्रासकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम शाद्वरदः प्रशान्तः। ब्रह्मा उवाच शृणुध्वमृषयः सर्वे शनिपीडाहरं महत्। कवचं शनिराजस्य सौरेरिदमनुत्तमम्। कवचं देवतावासं वज्रपञ्जरसंज्ञकम्। शनैश्चर प्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः। नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः। नासां वैवस्वतः पातु मुखं मे भास्करः सदा। स्निग्धकण्ठश्च मे कण्ठं भुज पातु महाभुजः। स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः। वक्ष्यः पातु यमभ्राता कुक्षिं पात्वसितस्तथा। नाभिं गृहपतिः पातु मन्दः पातु कटिं तथा। ऊरो ममान्तकः पातु यमो जानुयुगं तथा। पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः। अङ्गोपाङ्गानि सर्वाणि रक्षेन् मे सूर्यनन्दनः। इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः। न तस्य जायते पीडा प्रीतो भवति सूर्यजः। व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा। कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्ते सूर्यसुते व्यये जन्म द्वितीयगे। कवचं पठते नित्यं नत्पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं सौरेर्यन्निर्मितं पुरा। द्वादशाष्टम जन्मस्थ दोषान् नाशयते सदा। जन्मलग्नस्थितान् दोषान् सर्वान् नाशयते प्रभुः। श्रीराहुकवचम्। ओमस्य श्रीराहुकवचस्तोत्रमन्त्रस्य चन्द्रमा ऋषिः अनुष्टुभ छन्दः। राम बीजं नमः शक्तिः। स्वाहा कीलकं राहुकृतपीडानिवारणार्थे धनधान्य आयुरारोग्य आदि समृद्धिप्राप्त्यर्थे जपे विनियोगः। प्रणमामि सदा राहुं शूर्पाकारं किरीटिनं। सैंहिकेयं करालास्यं लोकानामभयप्रदं। नीलाम्बरः शिरः पातु ललाटं लोकवन्दितः। चक्षुषी पातु मे राहुः स्तोत्रे त्वर्धशरीरवान्। नासिकां मे धूम्रवर्णः शूलपाणिर्मुखं मम। जिह्वां मे सिंहिकासूनुः कण्ठं मे कण्ठिनाग्निका। भुजङ्गेशो भुजौ पातु नीलमाल्याम्बरः करौ। पातु वक्ष्यः स्थलं मन्त्री पातु कुक्षिं विदुन्तदुः। कटिं मे विकटः पातु ऊरो मे सुरपूजितः। स्वर्भानुर्जानुनी पातु जङ्घे मे पातु जाड्यः। गुल्फौ गृहपतिः पातु पादौ मे भीषणाकृतिः। सर्वाण्यङ्गानि मे पातु नीलचन्दनभूषणः। राहोरिदं कवचमृद्धिदवस्तुदं यो भक्त्या पठत्यनुदिनं नियतः शुचिः सन् प्राप्नोति कीर्तिमतुलां श्रियस्मृद्धियायुः। रारोग्यमात्मविजयं सहि तत्प्रसादात्। श्रीकेतुकवचम्। ओमस्य श्रीकेतुकवचस्तोत्रमहामन्त्रस्य त्र्यम्बक ऋषिः अनुष्टुभ छन्दः। केतुर्देवता कं बीजं नमः शक्तिः। केतुरिति कीलकं केतुकृतपीडानिवारणार्थे सर्वरोगनिवारणार्थे सर्वशत्रुविनाशनार्थे सर्वकार्यसिद्ध्यर्थे केतुप्रसादसिद्ध्यर्थे जपे विनियोगः। केतुं करालवदनं चित्रवर्णं किरीटिनं। प्रणमामि सदा केतुं ध्वजाकारं गृहेश्वरम्। चित्रवर्णः शिरः पातु भालं धूम्रसमद्युतिः। पातु नेत्रे पिङ्गलाक्ष श्रुति मे रक्तलोचनः। घ्राणं पातु सुवर्णाभ चिबुकं सिंहिकासुतः। पातु कण्ठं च मे केतु स्कन्दौ पातु ग्रहाधिपः। हस्तौ पातु सुरश्रेष्ठ कुक्षिं पातु महाग्रहः। सिंहासनः कटिं पातु मध्यं पातु महासुरः। उरु पातु महाशीर्षो जानुनीमेति कोपनः। पातु पादौ च मे क्रूरः सर्वाङ्गं नरपिङ्गलः। य इदं कवचं दिव्यं सर्वरोगविनाशनं सर्वशत्रुविनाशं च धारणाद्विजयी भवेत्। ॐ अस्य श्री शनैश्चर वज्रपञ्जर कवचस्य कश्यप ऋषिः अनुष्टुभ छन्दः। श्री शनैश्चर देवता श्री शनैश्चर प्रीत्यर्थे जपे विनियोगः। नीलाम्बरो नीलवपुः किरीटी गृध्रस्थितस्रासकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम शाद्वरदः प्रशान्तः। ब्रह्मा उवाच शृणुध्वमृषयः सर्वे शनिपीडाहरं महत्। कवचं शनिराजस्य सौरेरिदमनुत्तमम्। कवचं देवतावासं वज्रपञ्जरसंज्ञकम्।
शनैश्चर प्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः। नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः। नासां वैवस्वतः पातु मुखं मे भास्करः सदा। स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः। स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः। वक्ष्यः पातु यमभ्राता कुक्षिं पात्वसितस्तथा। नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा। ऊरो ममान्तकः पातु यमो जानुयुगं तथा। पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः। अङ्गोपाङ्गानि सर्वाणि रक्षेन् मे सूर्यनन्दनः। इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः। न तस्य जायते पीडा प्रीतो भवति सूर्यजः। व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा। कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्ते सूर्यसुते व्यये जन्म द्वितीयगे। कवचं पठते नित्यं नत्पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं सौरेर्यन्निर्मितं पुरा। द्वादशाष्टमजन्मस्थ दोषान् नाशयते सदा। जन्मलग्नस्थितान् दोषान् सर्वान् नाशयते प्रभुः। श्रीराहुकवचम्। ओमस्य श्रीराहुकवच स्तोत्रमन्त्रस्य चन्द्रमा ऋषिः अनुष्टुप् राम बीजं नमः शक्तिः। स्वाहा कीलकं राहुकृतपीडानिवारणार्थे। धनधान्य आयुरारोग्य आदि समृद्धिप्राप्त्यर्थे जपे विनियोगः। प्रणमामि सदा राहुं शूर्पाकारं किरीटिनं। सैंहिकेयं करालास्यं लोकानामभयप्रदं। नीलाम्बरः शिरः पातु ललाटं लोकवन्दितः। चक्षुषी पातु मे राहुः स्तोत्रे त्वर्धशरीरवान्। नासिकां मे धूम्रवर्णः शूलपाणिर्मुखं मम। जिह्वां मे सिंहिकासूनुः कण्ठं मे कण्ठिनाग्निका। भुजङ्गेशो भुजौ पातु नीलमाल्याम्बरः करौ। पातु वक्ष्यः स्थलं मन्त्री पातु कुक्षिं विदुन्तदुः। कटिं मे विकटः पातु ऊरो मे सुरपूजितः। स्वर्भानुर्जानुनी पातु जङ्घे मे पातु जाड्यः। गुल्फौ ग्रहपतिः पातु पादौ मे भीषणाकृतिः। सर्वाण्यङ्गानि मे पातु नीलचन्दनभूषणः। राहोरिदं कवचमृद्दिदवस्तुदं यो भक्त्या पठत्यनुदिनं नियतः शुचिः सन्। प्राप्नोति कीर्तिमतुलां श्रियस्मृद्धियायुः। रारोग्यमात्मविजयं सहि तत्प्रसादात्। श्रीकेतुकवचम्। ओमस्य श्रीकेतुकवचस्तोत्रमहामन्त्रस्य त्र्यम्बकऋषिः अनुष्टुप् केतुर्देवता कं बीजं नमः शक्तिः। केतुरिति कीलकं केतुकृतपीडानिवारणार्थे। सर्वरोगनिवारणार्थे सर्वशत्रुविनाशनार्थे सर्वकार्यसिद्ध्यर्थे केतुप्रसादसिद्ध्यर्थे जपे विनियोगः। केतुं करालवदनं चित्रवर्णं किरीटिनं। प्रणमामि सदा केतुं ध्वजाकारं गृहेश्वरम्। चित्रवर्णः शिरः पातु भालं धूम्रसमद्युतिः। पातु नेत्रे पिङ्गलाक्ष श्रुति मे रक्तलोचनः। घ्राणं पातु सुवर्णाभ चिबुकं सिंहिकासुतः। पातु कण्ठं च मे केतु स्कन्दौ पातु ग्रहाधिपः। हस्तौ पातु सुरश्रेष्ठ कुक्षिं पातु महाग्रहः। सिंहासनः कटिं पातु मध्यं पातु महासुरः। उरु पातु महाशीर्षो जानुनीमेति कोपनः। पातु पादौ च मे क्रूरः सर्वाङ्गं नरपिङ्गलः। य इदं कवचं दिव्यं सर्वरोगविनाशनं सर्वशत्रुविनाशं च धारणाद्विजयी भवेत्। ॐ अस्य श्रीशनैश्चरवज्रपञ्जरकवचस्य कश्यप ऋषिः अनुष्टुप् श्रीशनैश्चर देवता श्रीशनैश्चर प्रीत्यर्थे जपे विनियोगः। नीलाम्बरो नीलवपुः किरीटी गृध्रस्थितस्रासकरो धनुष्मान्। चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। ब्रह्मा उवाच शृणुध्वमृषयः सर्वे शनिपीडाहरं महत्। कवचं शनिराजस्य सौरेरिदमनुत्तमं। कवचं देवतावासं वज्रपञ्जरसंज्ञकं। शनैश्चर प्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः। नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः। नासां वैवस्वतः पातु मुखं मे भास्करः सदा। स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः। स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः। वक्ष्यः पातु यमभ्राता कुक्षिं पात्वसितस्तथा। नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा। ऊरो ममान्तकः पातु यमो जानुयुगं तथा। पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः।
अंगोपांगानि सर्वाणि रक्षेन् मे सूर्यनन्दनः इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्ते सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं नत्पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं सौरेर्यन्निर्मितं पुरा द्वादशाष्टम जन्मस्थ दोषान् नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान् नाशयते प्रभुः। श्रीराहुकवचम् ओमस्य श्रीराहुकवचस्तोत्रमन्त्रस्य चन्द्रमा ऋषिः अनुष्टुप् राम बीजं नमः शक्तिः स्वाहा कीलकं राहुकृतपीडानिवारणार्थे धनधान्य आयुरारोग्य आदि समृद्धि प्राप्त्यर्थे जपे विनियोगः प्रणमामि सदा राहुं शूर्पाकारं किरीटिनं सैंहिकेयं करालास्यं लोकानामभयप्रदं नीलाम्बरः शिरः पातु ललाटं लोकवन्दितः चक्षुषी पातु मे राहुः स्तोत्रे त्वर्धशरीरवान् नासिकां मे धूम्रवर्णः शूलपाणिर्मुखं मम जिह्वां मे सिंहिकासूनुः कण्ठं मे कण्ठिनाग्निका भुजङ्गेशो भुजौ पातु नीलमाल्याम्बरः करौ पातु वक्ष्यः स्थलं मन्त्री पातु कुक्षिं विदुन्तदुः कटिं मे विकटः पातु ऊरो मे सुरपूजितः स्वर्भानुर्जानुनी पातु जङ्घे मे पातु जाड्यः गुल्फौ ग्रहपतिः पातु पादौ मे भीषणाकृतिः सर्वाण्यङ्गानि मे पातु नीलचन्दनभूषणः राहोरिदं कवचमृद्दिदवस्तुदं यो भक्त्या पठत्यनुदिनं नियतः शुचिः सन् प्राप्नोति कीर्तिमतुलां श्रियस्मृद्धियायुः रारोग्यमात्मविजयं सहि तत्प्रसादात्। श्रीकेतुकवचम् ओमस्य श्रीकेतुकवचस्तोत्रमहामन्त्रस्य त्र्यम्बकऋषिः अनुष्टुप् केतुर्देवता कं बीजं नमः शक्तिः केतुरिति कीलकं केतुकृतपीडानिवारणार्थे सर्वरोगनिवारणार्थे सर्वशत्रुविनाशनार्थे सर्वकार्यसिद्ध्यर्थे केतुप्रसादसिद्ध्यर्थे जपे विनियोगः केतुं करालवदनं चित्रवर्णं किरीटिनं प्रणमामि सदा केतुं ध्वजाकारं गृहेश्वरं चित्रवर्णः शिरः पातु भालं धूम्रसमद्युतिः पातु नेत्रे पिङ्गलाक्ष श्रुति मे रक्तलोचनः घ्राणं पातु सुवर्णाभ चिबुकं सिंहिकासुतः पातु कण्ठं च मे केतु स्कन्दौ पातु ग्रहाधिपः हस्तौ पातु सुरश्रेष्ठ कुक्षिं पातु महाग्रहः सिंहासनः कटिं पातु मध्यं पातु महासुरः उरु पातु महाशीर्षो जानुनीमेति कोपनः पातु पादौ च मे क्रूरः सर्वाङ्गं नरपिङ्गलः य इदं कवचं दिव्यं सर्वरोगविनाशनं सर्वशत्रुविनाशं च धारणाद्विजयी भवेत्। ॐ अस्य श्रीशनैश्चरवज्रपञ्जरकवचस्य कश्यप ऋषिः अनुष्टुप् श्रीशनैश्चर देवता श्रीशनैश्चर प्रीत्यर्थे जपे विनियोगः नीलाम्बरो नीलवपुः किरीटी गृध्रस्थितस्रासकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। ब्रह्मा उवाच शृणध्वमृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चर प्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्रीशनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासां वयवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्ष्यः पातु यमभ्राता कुक्षिं पात्वसितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा ऊरो ममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन् मे सूर्यनन्दनः इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्ते सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं नत्पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं सौरेर्यन्निर्मितं पुरा द्वादशाष्टम जन्मस्थ दोषान् नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान् नाशयते प्रभुः। श्रीराहुकवचम्
ओमस्य श्रीराहुकवचस्तोत्रमन्त्रस्य चन्द्रमा ऋषिः अनुष्टुप् राम बीजं नमः शक्तिः स्वाहा कीलकं राहुकृतपीडानिवारणार्थे धनधान्य आयुरारोग्य आदि समृद्धि प्राप्त्यर्थे जपे विनियोगः। प्रणमामि सदा राहुं शूर्पाकारं किरीटिनं सैंहिकेयं करालास्यं लोकानामभयप्रदं नीलाम्बरः शिरः पातु ललाटं लोकवन्दितः चक्षुषी पातु मे राहुः स्तोत्रे त्वर्धशरीरवान् नासिकां मे धूम्रवर्णः शूलपाणिर्मुखं मम जिह्वां मे सिंहिका सूनुः कण्ठं मे कण्ठिनाग्निका भुजङ्गेशो भुजौ पातु नीलमाल्याम्बरः करौ पातु वक्ष्यः स्थलं मन्त्री पातु कुक्षिं विदुन्तदुः कटिं मे विकटः पातु ऊरो मे सुरपूजितः स्वर्भानुर्जानुनी पातु जङ्घे मे पातु जाड्यः गुल्फौ गृहपतिः पातु पादौ मे भीषणाकृतिः सर्वाण्यङ्गानि मे पातु नीलचन्दनभूषणः राहोरिदं कवचमृद्दिदवस्तुदं यो भक्त्या पठत्यनुदिनं नियतः शुचिः सन् प्राप्नोति कीर्तिमतुलां श्रियस्मृद्धियायुः रारोग्यमात्मविजयं सहि तत्प्रसादात्। श्रीकेतुकवचम् ओमस्य श्रीकेतुकवचस्तोत्रमहामन्त्रस्य त्र्यम्बकऋषिः अनुष्टुप् केतुर्देवता कं बीजं नमः शक्तिः केतुरिति कीलकं केतुकृतपीडानिवारणार्थे सर्वरोगनिवारणार्थे सर्वशत्रुविनाशनार्थे सर्वकार्यसिद्ध्यर्थे केतुप्रसादसिद्ध्यर्थे जपे विनियोगः। केतुं करालवदनं चित्रवर्णं किरीटिनं प्रणमामि सदा केतुं ध्वजाकारं गृहेश्वरं चित्रवर्णः शिरः पातु भालं धूम्रसमद्युतिः पातु नेत्रे पिङ्गलाक्ष श्रुति मे रक्तलोचनः घ्राणं पातु सुवर्णाभ चिबुकं सिंहिकासुतः पातु कण्ठं च मे केतु स्कन्दौ पातु ग्रहाधिपः हस्तौ पातु सुरश्रेष्ठ कुक्षिं पातु महाग्रहः सिंहासनः कटिं पातु मध्यं पातु महासुरः उरु पातु महाशीर्षो जानुनीमेति कोपनः पातु पादौ च मे क्रूरः सर्वाङ्गं नरपिङ्गलः य इदं कवचं दिव्यं सर्वरोगविनाशनं सर्वशत्रुविनाशं च धारणाद्विजयी भवेत्। ॐ अस्य श्रीशनैश्चरवज्रपञ्जरकवचस्य कश्यप ऋषिः अनुष्टुप् श्रीशनैश्चरदेवता श्रीशनैश्चरप्रीत्यर्थे जपे विनियोगः। नीलाम्बरो नीलवपुः किरीटी गृध्रस्थितस्रासकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम शाद्वरदः प्रशान्तः। ब्रह्मा उवाच शृणुध्वमृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्रीशनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासां वयवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्ष्यः पातु यमभ्राता कुक्षिं पात्वसितस्तथा नाभिं गृहपतिः पातु मन्दः पातु कटिं तथा ऊरो ममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन् मे सूर्यनन्दनः इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्ते सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं नत्पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं सौरेर्यन्निर्मितं पुरा द्वादशाष्टमजन्मस्थ दोषान् नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान् नाशयते प्रभुः। श्रीराहुकवचम् ओमस्य श्रीराहुकवचस्तोत्रमन्त्रस्य चन्द्रमा ऋषिः अनुष्टुप् राम बीजं नमः शक्तिः स्वाहा कीलकं राहुकृतपीडानिवारणार्थे धनधान्य आयुरारोग्य आदि समृद्धि प्राप्त्यर्थे जपे विनियोगः। प्रणमामि सदा राहुं शूर्पाकारं किरीटिनं सैंहिकेयं करालास्यं लोकानामभयप्रदं नीलाम्बरः शिरः पातु ललाटं लोकवन्दितः चक्षुषी पातु मे राहुः स्तोत्रे त्वर्धशरीरवान् नासिकां मे धूम्रवर्णः शूलपाणिर्मुखं मम
जिह्वां मे सिंहिका सूनुः कण्ठं मे कण्ठिनाग्निका भुजङ्गेशो भुजौ पातु नीलमाल्याम्बरः करौ पातु वक्ष्यः स्थलं मन्त्री पातु कुक्षिं विदुन्तदुः कटिं मे विकटः पातु ऊरो मे सुरपूजितः स्वर्भानुर्जानुनी पातु जङ्घे मे पातु जाड्यः गुल्फौ ग्रहपतिः पातु पादौ मे भीषणाकृतिः सर्वाण्यङ्गानि मे पातु नीलचन्दनभूषणः राहोरिदं कवचमृद्दिदवस्तुदं यो भक्त्या पठत्यनुदिनं नियतः शुचिः सन् प्राप्नोति कीर्तिमतुलां श्रियस्मृद्धियायुः रारोग्यमात्मविजयं सहि तत्प्रसादात् श्रीकेतुकवचम् ओमस्य श्रीकेतुकवचस्तोत्रमहामन्त्रस्य त्र्यम्बकऋषिः अनुष्टुप्छन्दः केतुर्देवता कं बीजं नमः शक्तिः केतुरिति कीलकं केतुकृतपीडानिवारणार्थे सर्वरोगनिवारणार्थे सर्वशत्रुविनाशनार्थे सर्वकार्यसिद्ध्यर्थे केतुप्रसादसिद्ध्यर्थे जपे विनियोगः केतुं करालवदनं चित्रवर्णं किरीटिनं प्रणमामि सदा केतुं ध्वजाकारं गृहेश्वरं चित्रवर्णः शिरः पातु भालं धूम्रसमद्युतिः पातु नेत्रे पिङ्गलाक्ष श्रुति मे रक्तलोचनः घ्राणं पातु सुवर्णाभ चिबुकं सिंहिकासुतः पातु कण्ठं च मे केतु स्कन्दौ पातु ग्रहाधिपः हस्तौ पातु सुरश्रेष्ठ कुक्षिं पातु महाग्रहः सिंहासनः कटिं पातु मध्यं पातु महासुरः उरु पातु महाशीर्षो जानुनीमेति कोपनः पातु पादौ च मे क्रूरः सर्वाङ्गं नरपिङ्गलः य इदं कवचं दिव्यं सर्वरोगविनाशनं सर्वशत्रुविनाशं च धारणाद्विजयी भवेत् ॐ अस्य श्रीशनैश्चरवज्रपञ्जरकवचस्य कश्यपऋषिः अनुष्टुप्छन्दः श्रीशनैश्चरदेवता श्रीशनैश्चरप्रीत्यर्थे जपे विनियोगः नीलाम्बरो नीलवपुः किरीटी गृध्रस्थितस्रासकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम शाद्वरदः प्रशान्तः ब्रह्मा उवाच शृणुध्वमृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम् ॐ श्रीशनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्ष्यः पातु यमभ्राता कुक्षिं पात्वसितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा ऊरो ममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन् मे सूर्यनन्दनः इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्ते सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं नत्पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं सौरेर्यन्निर्मितं पुरा द्वादशाष्टमजन्मस्थ दोषान् नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान् नाशयते प्रभुः श्रीराहुकवचम् ओमस्य श्रीराहुकवचस्तोत्रमन्त्रस्य चन्द्रमा ऋषिः अनुष्टुप्छन्दः रां बीजं नमः शक्तिः स्वाहा कीलकं राहुकृतपीडानिवारणार्थे धनधान्य आयुरारोग्य आदिसमृद्धिप्राप्त्यर्थे जपे विनियोगः प्रणमामि सदा राहुं शूर्पाकारं किरीटिनं सैंहिकेयं करालास्यं लोकानामभयप्रदं नीलाम्बरः शिरः पातु ललाटं लोकवन्दितः चक्षुषी पातु मे राहुः स्तोत्रे त्वर्धशरीरवान् नासिकां मे धूम्रवर्णः शूलपाणिर्मुखं मम जिह्वां मे सिंहिका सूनुः कण्ठं मे कण्ठिनाग्निका भुजङ्गेशो भुजौ पातु नीलमाल्याम्बरः करौ पातु वक्ष्यः स्थलं मन्त्री पातु कुक्षिं विदुन्तदुः कटिं मे विकटः पातु ऊरो मे सुरपूजितः स्वर्भानुर्जानुनी पातु जङ्घे मे पातु जाड्यः गुल्फौ ग्रहपतिः पातु पादौ मे भीषणाकृतिः सर्वाण्यङ्गानि मे पातु नीलचन्दनभूषणः राहोरिदं कवचमृद्दिदवस्तुदं यो भक्त्या पठत्यनुदिनं नियतः शुचिः सन् प्राप्नोति कीर्तिमतुलां श्रियस्मृद्धियायुः
रारोग्यमात्मविजयं सहि तत्प्रसादात् श्रीकेतुकवचम् ओमस्य श्रीकेतुकवचस्तोत्रमहामन्त्रस्य त्र्यम्बकऋषिः अनुष्टुप्छन्दः केतुर्देवता कं बीजं नमः शक्तिः केतुरिति कीलकं केतुकृतपीडानिवारणार्थे सर्वरोगनिवारणार्थे सर्वशत्रुविनाशनार्थे सर्वकार्यसिद्ध्यर्थे केतुप्रसादसिद्ध्यर्थे जपे विनियोगः केतुं करालवदनं चित्रवर्णं किरीटिनं प्रणमामि सदा केतुं ध्वजाकारं गृहेश्वरं चित्रवर्णः शिरः पातु भालं धूम्रसमद्युतिः पातु नेत्रे पिङ्गलाक्ष श्रुति मे रक्तलोचनः घ्राणं पातु सुवर्णाभ चिबुकं सिंहिकासुतः पातु कण्ठं च मे केतु स्कन्दौ पातु ग्रहाधिपः हस्तौ पातु सुरश्रेष्ठ कुक्षिं पातु महाग्रहः सिंहासनः कटिं पातु मध्यं पातु महासुरः उरु पातु महाशीर्षो जानुनीमेति कोपनः पातु पादौ च मे क्रूरः सर्वाङ्गं नरपिङ्गलः य इदं कवचं दिव्यं सर्वरोगविनाशनं सर्वशत्रुविनाशं च धारणाद्विजयी भवेत्। ॐ अस्य श्रीशनैश्चरवज्रपञ्जरकवचस्य कश्यपऋषिः अनुष्टुप्छन्दः श्रीशनैश्चरदेवता श्रीशनैश्चरप्रीत्यर्थे जपे विनियोगः नीलाम्बरो नीलवपुः किरीटी गृध्रस्थितस्रासकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम शाद्वरदः प्रशान्तः ब्रह्मा उवाच शृणध्वमृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम् ॐ श्रीशनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुज पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्ष्यः पातु यमभ्राता कुक्षिं पात्वसितस्तथा नाभिं गृहपतिः पातु मन्दः पातु कटिं तथा ऊरो ममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन् मे सूर्यनन्दनः इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्ते सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं नत्पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं सौरेर्यन्निर्मितं पुरा द्वादशाष्टमजन्मस्थ दोषान् नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान् नाशयते प्रभुः। श्रीराहुकवचम् ओमस्य श्रीराहुकवचस्तोत्रमन्त्रस्य चन्द्रमा ऋषिः अनुष्टुप्छन्दः रां बीजं नमः शक्तिः स्वाहा कीलकं राहुकृतपीडानिवारणार्थे धनधान्य आयुरारोग्य आदिसमृद्धिप्राप्त्यर्थे जपे विनियोगः प्रणमामि सदा राहुं शूर्पाकारं किरीटिनं सैंहिकेयं करालास्यं लोकानामभयप्रदं नीलाम्बरः शिरः पातु ललाटं लोकवन्दितः चक्षुषी पातु मे राहुः स्तोत्रे त्वर्धशरीरवान् नासिकां मे धूम्रवर्णः शूलपाणिर्मुखं मम जिह्वां मे सिंहिकासूनुः कण्ठं मे कण्ठिनाग्निका भुजङ्गेशो भुजौ पातु नीलमाल्याम्बरः करौ पातु वक्ष्यः स्थलं मन्त्री पातु कुक्षिं विदुन्तदुः कटिं मे विकटः पातु ऊरो मे सुरपूजितः स्वर्भानुर्जानुनी पातु जङ्घे मे पातु जाड्यः गुल्फौ गृहपतिः पातु पादौ मे भीषणाकृतिः सर्वाण्यङ्गानि मे पातु नीलचन्दनभूषणः राहोरिदं कवचमृद्दिदवस्तुदं यो भक्त्या पठत्यनुदिनं नियतः शुचिः सन् प्राप्नोति कीर्तिमतुलां श्रियस्मृद्धियायुः रारोग्यमात्मविजयं सहि तत्प्रसादात् श्रीकेतुकवचम् ओमस्य श्रीकेतुकवचस्तोत्रमहामन्त्रस्य त्र्यम्बकऋषिः अनुष्टुप्छन्दः केतुर्देवता कं बीजं नमः शक्तिः केतुरिति कीलकं केतुकृतपीडानिवारणार्थे सर्वरोगनिवारणार्थे सर्वशत्रुविनाशनार्थे सर्वकार्यसिद्ध्यर्थे केतुप्रसादसिद्ध्यर्थे जपे विनियोगः केतुं करालवदनं चित्रवर्णं किरीटिनं प्रणमामि सदा केतुं ध्वजाकारं गृहेश्वरं चित्रवर्णः शिरः पातु भालं धूम्रसमद्युतिः
पातु नेत्रे पिङ्गलाक्ष श्रुति मे रक्तलोचनः घ्राणं पातु सुवर्णाभ चिबुकं सिंहिकासुतः पातु कण्ठं च मे केतु स्कन्दौ पातु ग्रहाधिपः हस्तौ पातु सुरश्रेष्ठ कुक्षिं पातु महाग्रहः सिंहासनः कटिं पातु मध्यं पातु महासुरः उरु पातु महाशीर्षो जानुनीमेति कोपनः पातु पादौ च मे क्रूरः सर्वाङ्गं नरपिङ्गलः य इदं कवचं दिव्यं सर्वरोगविनाशनं सर्वशत्रुविनाशं च धारणाद्विजयी भवेत्। ॐ अस्य श्री शनैश्चर वज्रपञ्जर कवचस्य कश्यप ऋषिः अनुष्टुभ छन्दः श्री शनैश्चर देवता श्री शनैश्चर प्रीत्यर्थे जपे विनियोगः। नीलाम्बरो नीलवपुः किरीटी गृध्रस्थितस्रासकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम शाद्वरदः प्रशान्तः। ब्रह्मा उवाच शृणध्वमृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चर प्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पात्वसितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा ऊरो ममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन् मे सूर्यनन्दनः। इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्ते सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं नत्पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं सौरेर्यन्निर्मितं पुरा द्वादशाष्टम जन्मस्थ दोषान् नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान् नाशयते प्रभुः। श्रीराहु कवचम् ओमस्य श्रीराहु कवच स्तोत्रमन्त्रस्य चन्द्रमा ऋषिः अनुष्टुभ छन्दः राम बीजं नमः शक्तिः स्वाहा कीलकं राहुकृतपीडा निवारणार्थे धनधान्य आयुरारोग्य आदि समृद्धि प्राप्त्यर्थे जपे विनियोगः। प्रणमामि सदा राहुं शूर्पाकारं किरीटिनं सैंहिकेयं करालास्यं लोकानामभयप्रदं नीलाम्बरः शिरः पातु ललाटं लोकवन्दितः चक्षुषी पातु मे राहुः स्तोत्रे त्वर्धशरीरवान् नासिकां मे धूम्रवर्णः शूलपाणिर्मुखं मम जिह्वां मे सिंहिकासूनुः कण्ठं मे कण्ठिनाग्निका भुजङ्गेशो भुजौ पातु नीलमाल्याम्बरः करौ पातु वक्ष्यः स्थलं मन्त्री पातु कुक्षिं विदुन्तदुः कटिं मे विकटः पातु ऊरो मे सुरपूजितः स्वर्भानुर्जानुनी पातु जङ्घे मे पातु जाड्यः गुल्फौ ग्रहपतिः पातु पादौ मे भीषणाकृतिः सर्वाण्यङ्गानि मे पातु नीलचन्दनभूषणः। राहोरिदं कवचमृद्दिदवस्तुदं यो भक्त्या पठत्यनुदिनं नियतः शुचिः सन् प्राप्नोति कीर्तिमतुलां श्रियस्मृद्धियायुः रारोग्यमात्मविजयं सहि तत्प्रसादात्। श्रीकेतुकवचम् ओमस्य श्रीकेतुकवचस्तोत्रमहामन्त्रस्य त्र्यम्बकऋषिः अनुष्टुभ छन्दः केतुर्देवता कं बीजं नमः शक्तिः केतुरिति कीलकं केतुकृतपीडानिवारणार्थे सर्वरोगनिवारणार्थे सर्वशत्रुविनाशनार्थे सर्वकार्यसिद्ध्यर्थे केतुप्रसादसिद्ध्यर्थे जपे विनियोगः। केतुं करालवदनं चित्रवर्णं किरीटिनं प्रणमामि सदा केतुं ध्वजाकारं गृहेश्वरं चित्रवर्णः शिरः पातु भालं धूम्रसमद्युतिः पातु नेत्रे पिङ्गलाक्ष श्रुति मे रक्तलोचनः घ्राणं पातु सुवर्णाभ चिबुकं सिंहिकासुतः पातु कण्ठं च मे केतु स्कन्दौ पातु ग्रहाधिपः हस्तौ पातु सुरश्रेष्ठ कुक्षिं पातु महाग्रहः सिंहासनः कटिं पातु मध्यं पातु महासुरः उरु पातु महाशीर्षो जानुनीमेति कोपनः पातु पादौ च मे क्रूरः सर्वाङ्गं नरपिङ्गलः य इदं कवचं दिव्यं सर्वरोगविनाशनं सर्वशत्रुविनाशं च धारणाद्विजयी भवेत्। ॐ अस्य श्री शनैश्चर वज्रपञ्जर कवचस्य कश्यप ऋषिः अनुष्टुभ छन्दः
श्री शनैश्चर देवता श्री शनैश्चर प्रीत्यर्थे जपे विनियोगः नीलांबरो नीलवपुः किरीटी गृध्रस्थितस्रासकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः ब्रह्मा उवाच शृण्वमृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चर प्रीतिकरं सर्वसौभाग्यदायकम् ओम श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्ष्यः पातु यमभ्राता कुक्षिं पात्वसितस्तथा नाभिं गृहपतिः पातु मन्दः पातु कटिं तथा ओरो ममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन् मे सूर्यनन्दनः इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्ते सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं नत्पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं सौरेर्यन्निर्मितं पुरा द्वादशाष्टमजन्मस्थ दोषान् नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान् नाशयते प्रभुः श्रीराहुकवचम् ओमस्य श्रीराहुकवचस्तोत्रमन्त्रस्य चन्द्रमा ऋषिः अनुष्टुप्छन्दः राम बीजं नमः शक्तिः स्वाहा कीलकं राहुकृतपीडानिवारणार्थे धनधान्य आयुरारोग्य आदि समृद्धि प्राप्त्यर्थे जपे विनियोगः प्रणमामि सदा राहुं शूर्पाकारं किरीटिनं सैंहिकेयं करालास्यं लोकानामभयप्रदं नीलाम्बरः शिरः पातु ललाटं लोकवन्दितः चक्षुषी पातु मे राहुः स्तोत्रे त्वर्धशरीरवान् नासिकां मे धूम्रवर्णः शूलपाणिर्मुखं मम जिह्वां मे सिंहिका सूनुः कण्ठं मे कण्ठिनाग्निका भुजङ्गेशो भुजौ पातु नीलमाल्याम्बरः करौ पातु वक्ष्यः स्थलं मन्त्री पातु कुक्षिं विदुन्तदुः कटिं मे विकटः पातु ऊरो मे सुरपूजितः स्वर्भानुर्जानुनी पातु जङ्घे मे पातु जाड्यः गुल्फौ गृहपतिः पातु पादौ मे भीषणाकृतिः सर्वाण्यङ्गानि मे पातु नीलचन्दनभूषणः राहोरिदं कवचमृद्दिदवस्तुदं यो भक्त्या पठत्यनुदिनं नियतः शुचिः सन् प्राप्नोति कीर्तिमतुलां श्रियस्मृद्धियायुः रारोग्यमात्मविजयं सहि तत्प्रसादात् श्रीकेतुकवचम् ओमस्य श्रीकेतुकवचस्तोत्रमहामन्त्रस्य त्र्यम्बकऋषिः अनुष्टुप्छन्दः केतुर्देवता कं बीजं नमः शक्तिः केतुरिति कीलकं केतुकृतपीडानिवारणार्थे सर्वरोगनिवारणार्थे सर्वशत्रुविनाशनार्थे सर्वकार्यसिद्ध्यर्थे केतुप्रसादसिद्ध्यर्थे जपे विनियोगः केतुं करालवदनं चित्रवर्णं किरीटिनं प्रणमामि सदा केतुं ध्वजाकारं गृहेश्वरं चित्रवर्णः शिरः पातु भालं धूम्रसमद्युतिः पातु नेत्रे पिङ्गलाक्ष श्रुति मे रक्तलोचनः घ्राणं पातु सुवर्णाभ चिबुकं सिंहिकासुतः पातु कण्ठं च मे केतु स्कन्दौ पातु ग्रहाधिपः हस्तौ पातु सुरश्रेष्ठ कुक्षिं पातु महाग्रहः सिंहासनः कटिं पातु मध्यं पातु महासुरः उरु पातु महाशीर्षो जानुनीमेति कोपनः पातु पादौ च मे क्रूरः सर्वाङ्गं नरपिङ्गलः य इदं कवचं दिव्यं सर्वरोगविनाशनं सर्वशत्रुविनाशं च धारणाद्विजयी भवेत् ओम अस्य श्री शनैश्चर वज्रपञ्जर कवचस्य कश्यप ऋषिः अनुष्टुप्छन्दः श्री शनैश्चर देवता श्री शनैश्चर प्रीत्यर्थे जपे विनियोगः नीलांबरो नीलवपुः किरीटी गृध्रस्थितस्रासकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः ब्रह्मा उवाच शृण्वमृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चर प्रीतिकरं सर्वसौभाग्यदायकम् ओम श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः
नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासां वयवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्ष्यः पातु यमभ्राता कुक्षिं पात्वसितस्तथा नाभिं गृहपतिः पातु मन्दः पातु कटिं तथा ओरो ममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन् मे सूर्यनन्दनः इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्ते सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं नत्पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं सौरेर्यन्निर्मितं पुरा द्वादशाष्टमजन्मस्थ दोषान् नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान् नाशयते प्रभुः। श्रीराहुकवचम् ओमस्य श्रीराहुकवचस्तोत्रमन्त्रस्य चन्द्रमा ऋषिः अनुष्टुप् छन्दः राम बीजं नमः शक्तिः स्वाहा कीलकं राहुकृतपीडानिवारणार्थे धनधान्य आयुरारोग्य आदि समृद्धि प्राप्त्यर्थे जपे विनियोगः प्रणमामि सदा राहुं शूर्पाकारं किरीटिनं सैंहिकेयं करालास्यं लोकानामभयप्रदं नीलाम्बरः शिरः पातु ललाटं लोकवन्दितः चक्षुषी पातु मे राहुः स्तोत्रे त्वर्धशरीरवान् नासिकां मे धूम्रवर्णः शूलपाणिर्मुखं मम जिह्वां मे सिंहिका सूनुः कण्ठं मे कण्ठिनाग्निका भुजङ्गेशो भुजौ पातु नीलमाल्याम्बरः करौ पातु वक्ष्यः स्थलं मन्त्री पातु कुक्षिं विदुन्तदुः कटिं मे विकटः पातु ऊरो मे सुरपूजितः स्वर्भानुर्जानुनी पातु जङ्घे मे पातु जाड्यः गुल्फौ गृहपतिः पातु पादौ मे भीषणाकृतिः सर्वाण्यङ्गानि मे पातु नीलचन्दनभूषणः राहोरिदं कवचमृद्दिदवस्तुदं यो भक्त्या पठत्यनुदिनं नियतः शुचिः सन् प्राप्नोति कीर्तिमतुलां श्रियस्मृद्धियायुः रारोग्यमात्मविजयं सहि तत्प्रसादात्। श्रीकेतुकवचम् ओमस्य श्रीकेतुकवचस्तोत्रमहामन्त्रस्य त्र्यम्बकऋषिः अनुष्टुप् छन्दः केतुर्देवता कं बीजं नमः शक्तिः केतुरिति कीलकं केतुकृतपीडानिवारणार्थे सर्वरोगनिवारणार्थे सर्वशत्रुविनाशनार्थे सर्वकार्यसिद्ध्यर्थे केतुप्रसादसिद्ध्यर्थे जपे विनियोगः केतुं करालवदनं चित्रवर्णं किरीटिनं प्रणमामि सदा केतुं ध्वजाकारं गृहेश्वरं चित्रवर्णः शिरः पातु भालं धूम्रसमद्युतिः पातु नेत्रे पिङ्गलाक्ष श्रुति मे रक्तलोचनः घ्राणं पातु सुवर्णाभ चिबुकं सिंहिकासुतः पातु कण्ठं च मे केतु स्कन्दौ पातु ग्रहाधिपः हस्तौ पातु सुरश्रेष्ठ कुक्षिं पातु महाग्रहः सिंहासनः कटिं पातु मध्यं पातु महासुरः उरु पातु महाशीर्षो जानुनीमेति कोपनः पातु पादौ च मे क्रूरः सर्वाङ्गं नरपिङ्गलः य इदं कवचं दिव्यं सर्वरोगविनाशनं सर्वशत्रुविनाशं च धारणाद्विजयी भवेत्। ॐ अस्य श्रीशनैश्चरवज्रपञ्जरकवचस्य कश्यपऋषिः अनुष्टुप् छन्दः श्रीशनैश्चरदेवता श्रीशनैश्चरप्रीत्यर्थे जपे विनियोगः नीलाम्बरो नीलवपुः किरीटी गृध्रस्थितस्रासकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम शाद्वरदः प्रशान्तः। ब्रह्मा उवाच शृणध्वमृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्रीशनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासां वयवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्ष्यः पातु यमभ्राता कुक्षिं पात्वसितस्तथा नाभिं गृहपतिः पातु मन्दः पातु कटिं तथा ओरो ममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन् मे सूर्यनन्दनः इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः
न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्ते सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं नत्पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं सौरेर्यन्निर्मितं पुरा द्वादशाष्टमजन्मस्थ दोषान् नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान् नाशयते प्रभुः। श्रीराहुकवचम् ओमस्य श्रीराहुकवचस्तोत्रमन्त्रस्य चन्द्रमा ऋषिः अनुष्टुप्छन्दः राम बीजं नमः शक्तिः स्वाहा कीलकं राहुकृतपीडानिवारणार्थे धनधान्य आयुरारोग्य आदि समृद्धि प्राप्त्यर्थे जपे विनियोगः। प्रणमामि सदा राहुं शूर्पाकारं किरीटिनं सैंहिकेयं करालास्यं लोकानामभयप्रदं नीलाम्बरः शिरः पातु ललाटं लोकवन्दितः चक्षुषी पातु मे राहुः स्तोत्रे त्वर्धशरीरवान् नासिकां मे धूम्रवर्णः शूलपाणिर्मुखं मम जिह्वां मे सिंहिका सूनुः कण्ठं मे कण्ठिनाग्निका भुजङ्गेशो भुजौ पातु नीलमाल्याम्बरः करौ पातु वक्ष्यः स्थलं मन्त्री पातु कुक्षिं विदुन्तदुः कटिं मे विकटः पातु ऊरो मे सुरपूजितः स्वर्भानुर्जानुनी पातु जङ्घे मे पातु जाड्यः गुल्फौ ग्रहपतिः पातु पादौ मे भीषणाकृतिः सर्वाण्यङ्गानि मे पातु नीलचन्दनभूषणः राहोरिदं कवचमृद्दिदवस्तुदं यो भक्त्या पठत्यनुदिनं नियतः शुचिः सन् प्राप्नोति कीर्तिमतुलां श्रियस्मृद्धियायुः रारोग्यमात्मविजयं सहि तत्प्रसादात्। श्रीकेतुकवचम् ओमस्य श्रीकेतुकवचस्तोत्रमहामन्त्रस्य त्र्यम्बकऋषिः अनुष्टुप्छन्दः केतुर्देवता कं बीजं नमः शक्तिः केतुरिति कीलकं केतुकृतपीडानिवारणार्थे सर्वरोगनिवारणार्थे सर्वशत्रुविनाशनार्थे सर्वकार्यसिद्ध्यर्थे केतुप्रसादसिद्ध्यर्थे जपे विनियोगः। केतुं करालवदनं चित्रवर्णं किरीटिनं प्रणमामि सदा केतुं ध्वजाकारं गृहेश्वरं चित्रवर्णः शिरः पातु भालं धूम्रसमद्युतिः पातु नेत्रे पिङ्गलाक्ष श्रुति मे रक्तलोचनः घ्राणं पातु सुवर्णाभ चिबुकं सिंहिकासुतः पातु कण्ठं च मे केतु स्कन्दौ पातु ग्रहाधिपः हस्तौ पातु सुरश्रेष्ठ कुक्षिं पातु महाग्रहः सिंहासनः कटिं पातु मध्यं पातु महासुरः उरु पातु महाशीर्षो जानुनीमेति कोपनः पातु पादौ च मे क्रूरः सर्वाङ्गं नरपिङ्गलः य इदं कवचं दिव्यं सर्वरोगविनाशनं सर्वशत्रुविनाशं च धारणाद्विजयी भवेत्। ॐ अस्य श्रीशनैश्चरवज्रपञ्जरकवचस्य कश्यपऋषिः अनुष्टुप्छन्दः श्रीशनैश्चरदेवता श्रीशनैश्चरप्रीत्यर्थे जपे विनियोगः। नीलाम्बरो नीलवपुः किरीटी गृध्रस्थितस्रासकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम शाद्वरदः प्रशान्तः। ब्रह्मा उवाच शृणुध्वमृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्रीशनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्ष्यः पातु यमभ्राता कुक्षिं पात्वसितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा ऊरो ममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन् मे सूर्यनन्दनः इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्ते सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं नत्पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं सौरेर्यन्निर्मितं पुरा द्वादशाष्टमजन्मस्थ दोषान् नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान् नाशयते प्रभुः। श्रीराहुकवचम् ओमस्य श्रीराहुकवचस्तोत्रमन्त्रस्य चन्द्रमा ऋषिः अनुष्टुप्छन्दः
राम बीजं नमः शक्तिः स्वाहा कीलकं राहुः कृतपीडा निवारणार्थे धनधान्य आयुरारोग्य आदि समृद्धि प्राप्त्यर्थे जपे विनियोगः प्रणमामि सदा राहुं शूर्पाकारं किरीटिनं सैंहिकेयं करालास्यं लोकानामभयप्रदं नीलाम्बरः शिरः पातो ललाटं लोकवन्दितः चक्षुषी पातु मे राहुः स्तोत्रे त्वर्धशरीरवान् नासिकां मे धूम्रवर्णः शूलपाणिर्मुखं मम जिह्वां मे सिंहिकासूनुः कण्ठं मे कण्ठिनाग्निका भुजङ्गेशो भुजौ पातु नीलमाल्याम्बरः करौ पातु वक्ष्यः स्थलं मन्त्री पातु कुक्षिं विदुन्तदुः कटिं मे विकटः पातु ऊरो मे सुरपूजितः स्वर्भानुर्जानुनी पातु जङ्घे मे पातु जाड्यः गुल्फौ ग्रहपतिः पातु पादौ मे भीषणाकृतिः सर्वाण्यङ्गानि मे पातु नीलचन्दनभूषणः राहोरिदं कवचमृद्दिदवस्तुदं यो भक्त्या पठत्यनुदिनं नियतः शुचिः सन् प्राप्नोति कीर्तिमतुलां श्रियस्मृद्धियायुः रारोग्यमात्मविजयं सहि तत्प्रसादात् श्रीकेतुकवचम् ओमस्य श्रीकेतुकवचस्तोत्रमहामन्त्रस्य त्र्यम्बकऋषिः अनुष्टुप्छन्दः केतुर्देवता कं बीजं नमः शक्तिः केतुरिति कीलकं केतुकृतपीडानिवारणार्थे सर्वरोगनिवारणार्थे सर्वशत्रुविनाशनार्थे सर्वकार्यसिद्ध्यर्थे केतुप्रसादसिद्ध्यर्थे जपे विनियोगः केतुं करालवदनं चित्रवर्णं किरीटिनं प्रणमामि सदा केतुं ध्वजाकारं गृहेश्वरं चित्रवर्णः शिरः पातु भालं धूम्रसमद्युतिः पातु नेत्रे पिङ्गलाक्ष श्रुति मे रक्तलोचनः घ्राणं पातु सुवर्णाभ चिबुकं सिंहिकासुतः पातु कण्ठं च मे केतु स्कन्दौ पातु ग्रहाधिपः हस्तौ पातु सुरश्रेष्ठ कुक्षिं पातु महाग्रहः सिंहासनः कटिं पातु मध्यं पातु महासुरः उरु पातु महाशीर्षो जानुनी मेति कोपनः पातु पादौ च मे क्रूरः सर्वाङ्गं नरपिङ्गलः य इदं कवचं दिव्यं सर्वरोगविनाशनं सर्वशत्रुविनाशं च धारणाद्विजयी भवेत्।